संस्मरेन्नित्यमायुष्कामार्थसिद्धये। प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टमम् नवमम् भालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपतिम् द्वादशम् तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् परम्। विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते।